ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರಗಳು ನಾನು ಜಯಲಕ್ಷ್ಮಿ ಶ್ರೀಕಾಂತ್ ಆಕಳವಾಡಿ ಧಾರವಾಡ ಶ್ರೀಮಾತೆ ಶಾರದಾ ಸಾಹಿತ್ಯ ಸೇವಾ ವೇದಿಕೆ ಹಾಗೂ ದೇಹಾಂಗ ಜಾಗೃತಿ ಸಮಿತಿ ವತಿಯಿಂದ ಶ್ರೀ ಶಂಕರಾಚಾರ್ಯರ ಜಯಂತಿ ನಿಮಿತ್ತ ಶಂಕರಾಚಾರ್ಯರು ವಿರಚಿತ ಗಣೇಶ ಪಂಚರತ್ನ ಸೂತ್ರವನ್ನು ಹೇಳುತ್ತಿದ್ದೇನೆ ತಮೋದಕಂ ಸದಾ ವಿಮುಕ್ತಿ ಸಾಧಕಂ कलादरावतं सकं विलाशलोकरक्षरा रक्षकम् अनायकैकनायकं विनाशितेव दैत्यकं न ताशुभाशुनाशकं न मामितं विनाशकं न तेतरातिभीकरं न वोदितार्कभाश्वरं न न तादिकापधुद्धरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करम् मनस्करं नमस्कृतां नमस्करोमि भाश्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वगन्ध पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं रुदन्तरे निरन्तरं वसन्तमेव योगिनां तदेकदन्तमेव तं विचिन्तयामि सन्ततं महागणेशपञ्चरत्नमादरेण योऽन्वहम् प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुसाहितिं सुपुत्रतां समीहितायुरष्टभूतिमभ्युपैतिसोचिरात् इति श्रीशङ्करभगवतः कृतौ श्रीगणेशपञ्चरत्नस्तोत्रं सम्पूर्णं धन्यवादः